सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। कश्चन धान्यवणिक् किञ्चन गुरुकुलं द्रष्टुं गतवान्। गुरुकुलं धनयुक्तं तु न, तत्रत्या व्यवस्था अपि सामान्या एव। सर्वं दृष्ट्वा वणिक् उक्तवान्, भवद्भिः वाणिज्यदृष्ट्या चिन्तनीयं। भवतां चिन्तनं तु कालबाह्यम् अस्ति। नूतनानि परिवर्तनानि स्वागतीकरणीयानि। अत्रत्यायां व्यवस्थायां बहुधा परिवर्तनानि अपेक्ष्यन्ते। यदि परिवर्तनस्वीकरणमानसिकता भवेत् तर्हि एतस्य गुरुकुलस्य ख्यातिः वर्धेत। ख्यातिप्राप्त्युद्देशः नास्ति अस्माकं, गुरुकुलस्य आचार्यः अवदत्। अतः एव अस्य विकासः न जातः। ख्यातिः अस्ति चेदेव धनिकाः धनं दातुम् अर्हन्ति, जनाश्च गुरुकुलस्य प्रशंसां कुर्युः च। भवदुक्तम् अङ्गीकरोमि अहम्, किन्तु मम कश्चन प्रश्नः अस्ति भवतः वाणिज्यस्य विषये। मम वाणिज्यं तु सुविख्यातम्, अतः एव वणिक्मण्डले मम विशेषगौरवम् अस्ति। तदस्तु, भवतः प्रश्नः कः? वणिक् अपृच्छत्। भवान् धान्यवणिक् ननु? कीदृशानि धान्यानि क्रीयन्ते भवता? सर्वथा उत्कृष्टानि एव धान्यानि। यदि गुणस्तरन्यूनतायुक्तानि धान्यानि प्राप्येरन् तर्हि किं कुर्यात् भवान्? तानि तु तिरस्करिष्यामि। गुणस्तरहीनता कथमपि न सह्यते मया। श्रीमन्, वयं तु न तादृशाः। सर्वविधाः छात्राः अपि प्राप्यन्ते अस्माभिः। धनिकाः, निर्धनाः, दुर्बलाः, प्रबलाः, बुद्धिमन्तः, अचतुराः, ग्रामीणाः, नगरीयाः, उच्चकुलजनाः, निम्नकुलजाताः इत्यादयः अनेकविधाः बालाः आयान्ति गुरुकुलम्। तेषु कोऽपि न तिरस्क्रियते अस्माभिः। सर्वान् सम्यक् अध्याप्य उत्तमविद्यावतः कर्तुं सर्वदा प्रयासं कुर्मः वयम्। वयं स्मः शिक्षकाः, न तु वणिजः। उत्तमानां विद्यावतां निर्माणम् अस्माकं धर्मः। तं धर्मं श्रद्धया पालयामः वयम्। अन्येषु अंशेषु अस्माकम् आस्था न भवति। एतत् श्रुत्वा सः वणिक्, भवता युक्तमेव उच्यते। यः प्राप्तः तं परिष्कर्तुं शिक्षकाः एव समर्थाः इति उक्त्वा आचार्यं नमस्कृत्य प्रभूतं धनं गुरुकुलाय दत्त्वा ततः निर्गतवान्।